अथ 83तमः सर्गः। ततः समुत्थितः कल्यमास्थाय स्यन्दनोत्तमम् प्रययौ भरतः शीघ्रम् रामदर्शनकाम्यया। अग्रतः प्रययुस्तस्य सर्वे मन्त्रिपुरोहिताः अधिरुह्य हरैर्युक्तान् रथान् सूर्यरथोपमान् नवनागसहस्राणि कल्पितानि यथाविधि। अन्वयुर्भरतम् यान्तमिक्ष्वाकुकुलनन्दनम् षष्टिरथसहस्राणि धन्विनो विविधायुधाः। अन्वयुर्भरतम् यान्तम् राजपुत्रम् यशस्विनम् 100 सहस्राण्यश्वानाम् समारूढानि राघवम्। अन्वयुर्भरतम् यान्तम् राजपुत्रम् यशस्विनम् कैकेयी च सुमित्रा च कौसल्या च यशस्विनी। रामानयन सन्तुष्टा ययुर्यानेन भास्वता प्रयाताश्चार्यसङ्घाता रामम् द्रष्टुम् सलक्ष्मणम्। तस्यैव च कथाश्चित्राः कुर्वाणा हृष्टमानसाः मेघश्यामम् महाबाहुम् स्थिरसत्त्वम् दृढव्रतम् कदा द्रक्ष्यामहे रामम् जगतः शोकनाशनम्। दृष्ट एव हि नः शोकमपनेष्यति राघवः तमः सर्वस्य लोकस्य समुद्यन्निव भास्करः। इत्येवम् कथयन्तस्ते सम्प्रहृष्टाः कथाः शुभाः परिष्वजानाश्चान्योन्यम् ययुर्नागरिकास्तदा। ये च तत्रापरे सर्वे सम्मता ये च नैगमाः रामम् प्रति ययुर्हृष्टाः सर्वाः प्रकृतयः शुभाः। मणिकाराश्च ये केचित् कुम्भकाराश्च शोभनाः सूत्रकर्मविशेषज्ञा ये च शस्त्रोपजीविनः। मायूरकाः क्राकचिका वेधकारोचकास्तथा दन्तकाराः सुधाकारा ये च गन्धोपजीविनः। सुवर्णकाराः प्रख्यातास्तथा कम्बलकारकाः स्नापकोष्णोदका वैद्या धूपकाः शौण्डिकास्तथा रजकास्तुन्नवायाश्च ग्रामघोषमहत्तराः शैलूषाश्च सहस्रेभिर्यान्ति कैवर्तकास्तथा। समाहिता वेदविदो ब्राह्मणा वृत्तसम्मताः गोरथैर्भरतम् यान्तमनुजग्मुः सहस्रशः। सुवेशाः शुद्धवसनास्ताम्रमृष्टानुलेपिनः सर्वे ते विविधैर्यानैः शनैर्भरतमन्वयुः। प्रहृष्टमुदिता सेना सान्वयात् कैकयीसुतम् भ्रातुरानयने यातम् भरतम् भ्रातृवत्सलम्। ते गत्वा दूरमध्वानम् रथयानाश्वकुञ्जरैः समासेदुस्ततो गङ्गाम् शृङ्गवेरपुरम् प्रति। यत्र रामसखा वीरो गुहो ज्ञातिगणैर्वृतः निवसत्यप्रमादेन देशम् तम् परिपालयन्। उपेत्यतीरम् गङ्गायाश्चक्रवाकैरलङ्कृतम् यवतिष्ठत सा सेना भरतस्यानुयायिनी। निरीक्ष्यानुस्थिताम् सेनाम् ताम् च गङ्गाम् शिवोदकाम् भरतः सचिवान् सर्वानब्रवीद्वाक्यकोविदः। निवेशयत मे सैन्यमभिप्रायेण सर्वतः विश्रान्ताः प्रतरिष्यामश्व इमाम् सागरङ्गमाम्। दातुम् च तावदिच्छामि स्वर्गतस्य महीपतेः और्ध्वदेहनिमित्तार्थमवतीर्योदकम् नदीम्। तस्यैवम् ब्रुवतो मात्यास्तथेत्युक्त्वा समाहिताः न्यवेशयंस्तांश्छन्देन स्वेन स्वेन पृथक् पृथक्। निवेश्य गङ्गामनुताम् महानदीम् चमूम् विधानैः परिबर्हशोभिनीम्। उवास रामस्य तदा महात्मनो विचिन्तमानो भरतो निवर्तनम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 83तमः सर्गः।